जपाकुसुमसंकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधे शङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं तरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बोधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धेभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमिळालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रम् एमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायमावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहु प्रणमाम्यहम् पलाशपुष्पसंकाशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं ब्रह्मा त्रिपुरान्तकारी भानुशशि भूमिसुतो बुधश्च गुरु च शुक्र शनिराहुकेतवः सर्वैः ग्रहशान्तिकरा भवन्तु।